नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी तिरुवोण अनुबन्ध उत्सवदिनेषु सप्लैको संघस्य विपणि निर्णयं जनाः सम्यक् स्वीकृतवन्तः इति पश्चात्तले भाविनि सप्लैको वस्तूनि रेशन संघद्वारा अपि विक्रेतुं पद्धतिं सप्लैको आविष्करोति। तण्डुलं विविध नित्योपयोगवस्तूनि धान्यानि च ऊनमूल्ये उपभोक्तृषु रेशन संघद्वारा विक्रेतुमेव पद्धतिः। सप्लैको वस्तूनि विक्रेतुं सौकर्यं दत्त्वा रेशन व्यापारिणां धनार्जनं समाहर्तुं सप्लैको संघस्य सदा विपण्यां सान्निध्यं विपुलीकर्तुं च अनेन शक्यते। भारतसर्वकारः भूटान् राष्ट्रे द्वयोः रेल मार्गयोः निर्माणपद्धतिं प्रारभते। भूटान् राष्ट्रेण सह वाणिज्यवित्तसम्बन्धम् ऊर्जितरूपेण प्रचलितुमेव भारतसर्वकारस्य निर्णयः। भूटान् राष्ट्रे वर्धितरीत्या चीनाराष्ट्रस्य व्यवधानपश्चात्तले एव विदेशमन्त्रालयः सत्वरमेव रेल विकासपद्धतिं प्रख्यापयामास। एतदर्थं भारतसर्वकारः 400 कोटि रूप्यकाणि व्ययीकरिष्यति। अतीतवर्षे प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयस्य भूटान् पर्यटनवेलायामेव अस्याः पद्धत्याः हस्ताक्षरं कृतवान् आसीत्। आसां राज्यस्य कोक्राझार् नगरं पश्चिमबङ्गाल् राज्यस्य बनार्हट् नगरं च भूटान् राष्ट्रस्य गलेफु संचे नगरे रेल मार्गेण सम्बन्धितमेव पद्धतिः। धन्यवादः।